चरक हमें कहना चाहते हैं कि मैं बिखेर देता हूँ चंद अल्फाज अंजुमन में, मैं बिखेर देता हूँ चंद अल्फाज अंजुमन में, तुम छूकर उन्हें गज़ल बना देना, तुम छूकर उन्हें गज़ल बना देना। यानी कि मैंने कुछ श्लोकों की रचना की है इस संहिता में। ये संपूर्ण आयुर्वेद नहीं है, इन शब्दों के परे भी बहुत कुछ छुपा हुआ है। भगवान चरक की हमसे ये अपेक्षा है कि हम पारायण कर कर, हम भक्ति योग से, ज्ञान योग से और कर्म योग से इन रहस्यों को उद्घाटित करें। तो आइए पारायण की इस अनूठी, अनुपम और सुंदर कड़ी को आगे बढ़ाते हैं। आज हम देखने जाएंगे योजना चतुष्क, यानी कि चरक सूत्र स्थान 21वें अध्याय से लेकर 24वें अध्याय तक की रचना। सर्वप्रथम आतुर रक्षा स्तोत्र। अपने दिल पर हाथ रखकर तमाम विश्व के सभी प्राणियों पर करुणा भाव रखकर आतुर रक्षा स्तोत्र का पठन करते हैं। कृत्यानां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षा कर्म करिष्यामि ब्रह्मा तद् अनुमन्यताम्। नागा पिशाच गन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तु निवासाश्च पान्तु त्वां ते नमस्कृताः। पान्तु त्वान्मुनयो ब्राह्म्य दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः। अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यानन् अपानन् ते पर्जन्या अभिरक्षतु। प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डलं चक्षुः सूर्यदिशश्चोत्रे चन्द्रमा पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वप्यायन्त्यापो रोमाणि ओषधयस्तथा। आकाशं खानि ते पान्तु देहं तव वसुन्धरा। वैश्वानरश्च पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो। एतादेहे विशेषेण तव नित्या हि देवताः एतस्त्वं सततं पान्तु दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। एकविंशो अध्यायः अथातो अष्टौ निन्दितयम् अध्यायं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः। इह खलु शरीरम् अधिकृत्य अष्टौ पुरुषा निन्दिता भवन्ति तद्यथा अतिदीर्घश्च अतिरस्वश्च अतिलोमा च अलोमा च अतिकृष्णश्च अतिगौरश्च अतिस्थूलश्च अतिकृशश्च इति। तत्र अतिस्थूलकृशयोर्भूय एव परे निन्दितविशेषा भवन्ति। अतिस्थूलस्य तावद् आयुषो ह्रासो जवोपरोधाः कृच्छ्रव्यवायता दौर्बल्यं दौर्गन्ध्यं स्वेदाबाधाः क्षुदतिमात्रं पिपासातियोगश्च इति भवन्ति अष्टौ दोषाः। तदतिस्थूल्यम् अतिसम्पूर्णात् गुरुमधुरशीत स्निग्ध उपयोगात् अव्यायामात् अव्यवायात् दिवास्वप्नात् हर्षनित्यत्वात् अचिन्तनात् बीजस्वभावाच्च उपजायते। तस्य हि अतिमात्र मेधस्विन मेद एव उपजीयते न तथेतरधातवाः। तस्माद् आयुषो ह्रासः शैथिल्यात् स्वकुमार्यात् गुरुत्वाच्च मेधसो जवोपरोधः शुक्रबाहुत्वात् मेधसा वृतमार्गत्वाच्च कृच्छ्रव्यवायता दौर्बल्यम् असमत्वात् धातूनां दौर्गन्ध्यं मेधोदोषात् मेधसाः स्वभावात् स्वेदत्वाच्च मेधसाः श्लेष्मसंसर्गात् विष्यन्दत्वात् बहुत्वात् गुरुत्वात् व्यायाम असहत्वाच्च स्वेदाबाधाः तीक्ष्ण अग्नित्वात् प्रभूत कोष्ठवायुत्वाच्च क्षुदतिमात्रं पिपासातियोगश्च इति भवन्ति च अत्र। मेधसा अवृतमार्गत्वात् वायुकोष्ठे विशेषता चरणसन्तुक्षयत्यग्निम् आहारं शोषयत्यपि तस्मात् स शीघ्रं जरति आहारं च अतिकाङ्क्षति विकारांश अश्नुते घोरान् काश्चित् कालव्यतिक्रमात् एताव उपद्रवकरो विशेषात् अग्निमारुतौ एतौ हि दहता स्थूलं वन्दावो वनं यथा मेधस्यतीव संवृद्धे सहसैव अनिलादयः विकारान् दारुणान् कृत्वा नाशयन्त्याशु जीवितम्। मेधो मांसति वृद्धत्वात् चलस्फिगगुदस्तनः
अयथो उपचयो उत्साहो नरो अतिस्थूल उच्यते इति मेदस्विनो दोषा हेतवो रूपमेव च निर्दिष्टं वक्ष्यते वाच्यम् अतिकार्षेत्वतः परं सेवा वृक्षान्नपानानां लङ्घनं प्रमिताशनं क्रियातियोगशोकश्च वेगनिद्रा विनिग्रहः वृक्षस्य उद्वर्तनं स्थानस्य अभ्यासः प्रकृतिर्जरा विकारानुशया क्रोधाः कुर्वन्ति अतिकृशं नरं व्यायामम् अतिसौभित्यं शुद्धिपासा समयोरौषधं कृशो न सहते तद्वत् अतिशीतोष्णमैथुनं प्लीहाकाशक्षयश्वासो गुल्मो अर्षांसि उदराणि च कृशं प्रायविधावन्ति रोगाश्च ग्रहणीगताः शुष्कस्फीक उदरग्रीवो धमनीजालसन्तताः त्वगस्तिशेषोऽतिकृशः स्थूलपर्वो नरो मतः सततं व्याधितापेतौ अतिस्थूलकृशो नरो सततं चोपचर्यो हि कर्षणबृहणैरपि स्थौल्यकार्षे वरं कार्षं समोपकरणौ हितौ यद्दुभौ व्याधिरागच्छेत् स्थूलम् एव अतिपीडयेत् सममांसप्रमाणस्तु समसंहननो नरः दृढेन्द्रियो विकाराणां न बलेन अभिभूयते शुत्पिपासा तपसः शीतव्यायामसंसहाः समपक्ता समजराः सममांसचयो मतः गुरु च तर्पणं चेष्टं स्थूलानां कर्षणं प्रति कृशानां बृहणार्थं च लघुसन्तर्पणं च यत् वातघ्न अन्नपानानि श्लेष्ममेदोहराणि च वृक्षोषणावस्त्यस्तीक्ष्णा वृक्षाणि ऊर्ध्वर्तनानि च गुरुचिभद्रमुस्तानां प्रयोगैस्त्रैफलस्तथा तक्रारिष्टप्रयोगश्च प्रयोगौ माक्षिकस्य च बुढङ्गं नागरं क्षाराः काललोहरजो मधु यवा अमलकचूर्णं च प्रयोगः श्रेष्ठ उच्यते बिल्वादिपञ्चमूलस्य प्रयोगः शोद्रसंयुताः शिलाजतुप्रयोगश्च स अग्निमन्थरसापराः प्रशातिका प्रियङ्गुश्च श्यामाकायवकायवाः जूर्णाब्वाः कोद्रवामुद्गाः कुलत्ताश्च चक्रमुद्गकाः आढकीनाञ्च बीजानि पटोल अमलकैः सह भोजनार्थं प्रयोज्यानि पानं च अनुमधूदकम् अरिष्टांश्च अनुपानार्थे मेदो मांस कफापहान् अतिस्थौल्यविनाशाय संविभज्य प्रयोजयेत् प्रजागरन् व्यवायञ्च व्यायामं चिन्तनानि च स्थौल्यम् इच्छन् परित्यक्तुं क्रमेण अभिप्रवर्धयेत् स्वप्नो हर्षासुखाशय्या मनसो निर्वृत्तिशमः चिन्ताव्यायाम अविरामाः प्रियदर्शनं नवान्नानि नवं मद्यं ग्राम्यानुपोदकरसाः संस्कृतानि च मांसानि दधिसर्पी पयांसि च इक्ष्वाशालयो माषा गोधूमा गुडवैकृतं वस्तया स्निग्धमधुरास्तैलाभ्यङ्गश्च सर्वदा स्निग्धम् उद्वर्तनं स्नानं गन्धमाल्यानि सेवनं शुक्लं वासो यथा कालं दोषाणाम् अवसेचनं रसायनानां दृश्याणां योगानाम् उपसेवनं हत्वा अतिकार्षम् आधत्ते नृणाम् उपचयं परम् अचिन्तनाच्च कार्याणां ध्रुवं सन्तर्पणेन च स्वप्नप्रसङ्गाच्च नरो वराह इव पुष्यति यदा तु मनसि क्लान्ते कर्मात्मानाक्लमान्वितः विषयेभ्यो निवर्तन्ते तदा स्वपिति मानवाः निद्रायत्तं सुखं दुःखं पुष्टिकार्षं बलाबलं वृषता क्लिबता ज्ञानम् अज्ञानं जीवितं न च अकाले अतिप्रसङ्गाच्च न च निद्रा निषेविता सुखायुषी परा कुर्यात् कालरात्रि रिवापरा सैव युक्ता पुनर्युङ्गे निद्रा देहं सुखायुषा पुरुषं योगिनं सिञ्जा सत्या बुद्धिरिवागता गीत अध्ययन मध्य स्त्री कर्मम् आराध्वकर्षिताः अजीर्णिनाः क्षताक्षिणा वृद्धा बालास्तथा बलाः तृष्णा अतिसारशूलार्ताः श्वासिनो हिक्कीनाः कृशाः पतित अभिहतोन्मत्ताः क्लान्ता यान प्रजागरैः क्रोधशोकभयक्लान्ता दिवा स्वप्नोचिताश्चर्ये सर्व एते दिवा स्वप्नं सेवेरन सार्वकालिकं धातुसाम्यं तथा हि येषां बलं चापि उपजायते श्लेष्मा पुष्णाति चाङ्गानि स्थैर्यं भवति चायुषः ग्रीष्मे त्वादानवृक्षाणां वर्धमाने च मारुते रात्रीणां च अतिसंक्षेपात् दिवा स्वप्ना प्रशस्यते ग्रीष्मवर्षेषु कालेषु दिवा स्वप्नात् प्रकुप्यताः श्लेष्मपित्ते अङ्गमर्दो अग्निनाशश्च प्रलेपो हृदयस्य च शोफरोचकरुल्लास पीनस अर्धावभेदकाः कोठ उरुक्पिडकाकण्डुस्तन्द्रा कासो गलामयः स्मृतिबुद्धिप्रमोहश्च संरोधा स्रोतसां ज्वराः
भवेत् नूनां दिवा स्वप्नस्य अहितस्य निषेवणात् तस्माद् हिताहितं स्वप्नं बुद्ध्वा स्वप्न्यात् सुखं बुधाः रात्रौ जागरणं वृक्षं स्निग्धं प्रस्वपनं दिवा अवृक्षम् अनभिषन्धि त्वासीन प्रचलायितं देहवृत्तौ यथा आहारस्तथा स्वप्नस्सुखो मतः स्वप्न आहारसमुत्तेज स्थौल्यकार्षे विशेषताः अभ्यङ्ग उत्सादनं स्नानं ग्राम्यानुपोदकारसाः शाल्यान्नं सदधिक्षीरं स्नेहो मद्यं मनःसुखं मनसो अनुगुणा गन्धाः शब्दाः संवाहनानि च चक्षुषोस्तर्पणं लेपाः शिरसो वदनस्य च स्वास्तीर्णं शयनं विष्म सुखं कालस्तथोचिताः अनयन्त्यच्चिरात् निद्रां प्रनष्टा योनिमित्तताः कायस्य शिरश्च एव विरेकच्छर्दनं भयं चिन्ता क्रोधस्तथा धूमो व्यायामो रक्तमोक्षणम् उपवासो सुखाशय्यं सत्त्वौदार्यं तमोजयाः निद्राप्रसङ्गमहितं वारयन्ति समुत्थितम् एत एव च विज्ञाय निद्रानाशस्य हेतवाः कार्यं कालो विकारश्च प्रकृतिरायुरेव च तमोभवा च मनःशरीरश्रमसम्भवा च आगन्तुकी व्याध्यानुवर्तिनी च रात्रिस्वभावप्रभवा च निद्रा रात्रिस्वभावप्रभवा मताया तां भूतधात्री प्रवदन्ति तज्ञाः तमोभवाम् आहुरागस्य मूलं शेषा पुनर्व्याधिषु निर्दिशन्ति तत्र श्लोकाः निन्दिताः पुरुषास्तेषां यौ विशेषेण निन्दितो निन्दिते कारणं दोषास्तयोर्निर्निन्दितभेषजम् येभ्यो यदा हिता निद्रा येभ्यश्चाप्यहिता यदा अतिनिद्राया अनिद्राय भेषजं यद्भवाचसा या यथा प्रभवा च निद्रा तत्सर्वमत्रिजाः अष्टौ निन्दितसङ्ख्याते व्याजहार पुनर्वसुः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने अष्टौ निन्दितयो नाम एकविंशतिमो अध्यायः द्वाविंशोऽध्यायः अथातो लङ्घनबृहण्यम् अध्यायं व्याख्यास्यामः इति अस्माः भगवान् आत्रेयः तपस्वाध्यायन निरतान् आत्रेयः शिष्यसत्तमान् षड् अग्निवेशप्रमुखान् उक्तवान् परिचोदयन् लङ्घनं बृहणन् काले रुक्षणं स्नेहनं तथा स्वेदनं स्तम्भनं च एव जानीते ह्यः स एव भिषक् तमुक्तवन्तम् आत्रेयम् अग्निवेश उवाचः भगवन् लङ्घनं किं स्वलङ्घनीयाश्च कीदृशाः बृहणं बृहणीयाश्च रुक्षणीयाश्च रुक्षणं के स्नेहाः स्नेहणीयाश्च स्वेदा स्वेद्याश्च के मताः स्तम्भनं स्तम्भनीयाश्च वक्तुम् अर्हसि तद्गुरो लङ्घनप्रभृतीनां च क्षन्नाम् येषां समासतः कृताकृतातिवृत्तानां लक्षणं वक्तुमर्हसि तदग्निवेशस्य वचो निशम्य गुरुरब्रवीत् यत्किञ्चित् लाघवकरं देहे तत् लङ्घनं स्मृतं बृहत्वं यच्छरीरस्य जनयेत् तच्च बृंहणं रोक्षं खरत्वं वैशद्यं यत्कुर्यात् तद्धिरुक्षणं स्नेहनं स्नेहविषन्दमार्दवक्लेदकारकं स्तम्भगौरवशीतघ्नं स्वेदनं स्वेदकारकं स्तम्भनं स्तम्भयति यद्गतिमन्तञ्चलं ध्रुवं लघूष्णतीक्ष्णविशदं रूक्षं सूक्ष्मं खरं सरं कठिनं चैव यद्द्रव्यं प्रायस्तत्लङ्घनं स्मृतं गुरुशीतं मृदुस्निग्धं बहलं स्थूलपिच्छलं प्रायो मन्दं स्थिरं श्लक्ष्णं द्रव्यं बृंहणम् उच्यते वृक्षं लघुखरं तीक्ष्णम् उष्णं स्थिरमपिच्छलं प्रायशः कठिनं चैव यद्द्रव्यं तद्धिरुक्षणं द्रवं सूक्ष्मं सरं स्निग्धं पिच्छलं गुरुशीतलं प्रायो मन्दं मृदं च यद्द्रव्यं तत्स्नेहनं मतम् उष्णं तीक्ष्णं सरं स्निग्धं रुक्षं सूक्ष्मं द्रवं स्थिरं द्रव्यं गुरु च यत्प्रायस्तद्धि स्वेदनमुच्यते शीतं मन्दं मृदुश्लक्ष्णं रुक्षं सूक्ष्मं द्रवं स्थिरं यद्द्रव्यं लघु च उद्दिष्टं प्रायस्तत्स्तम्भनं स्मृतम् चतुष्प्रकारा संशुद्धि पिपासा मारुतातपो पाचनानि उपवासश्च व्यायामश्च इति लङ्घनं प्रभूतश्लेष्मपित्ताश्रमलाः संसृष्टमारुताः बृहच्छरीरा बलिनो लङ्घनीया विशुद्धिभिः येषां मन्दबला रोगाः कफपित्तसमुत्थिताः वम्यतिसारहृद्रोग विसुच्य अलसकज्वराः विबन्धगौरवोद्गार रुल्लास अरुचुकादयाः वाचनैस्तान् विषक्प्राज्ञाः प्रायेण आदाव उपाचरेत् एत एव यथोद्दिष्टा येषाम् अल्पबलागदाः पिपासा निग्रहिस्तेषाम् उपवासैश्चरतान् जयेत् रोगान् जयेत् मध्यबलान् व्यायाम आतपमारुतैः बलिनां किं पुनर्येषां रोगाणाम् अवरं बलम् त्वग्दोषीणां प्रमीढानां स्निग्धाविशन्धिब्रूहीणां शिशिरे लङ्घनं शस्तम् अपि वातविकारिणाम् अदिग्धविद्धम् अक्लिष्टं वयस्थं सात्म्यचारिणां
मृगमत्स्यविहङ्गानां मांसं बृहणम् उच्यते। क्षीणाक्षता कृशा वृद्धा दुर्बला नित्यमध्वकाः श्रीमद्यनित्या ग्रीष्मे च बृहणीया नरा स्मृताः शोषार्षुग्रहणिदोषैः व्याधिभिः कर्षिताश्रये तेषां क्रव्यात् मांसानां बृंहणा लघवोरसाः स्नानम् उत्सादनं स्वप्नो मधुरा स्नेहवस्तयाः शर्करा क्षीरसर्पिंषि सर्वेषां विद्धि बृंहणं कटुतिक्तकषायाणां सेवनं स्त्रीषु असंयमाः खलिपिन्याकतक्राणां मध्वादीनां च रुक्षणम् अभिषिन्ना महादोषा मर्मस्था व्याधयश्रये उरुस्तम्भप्रभृतया रूक्षणीयानि दर्शिताः स्नेहा स्नेहितव्याश्च स्वेदाः स्वेद्याश्रये नराः स्नेहाध्याये मयोक्तास्ते स्वेदाख्ये च सविस्तरं द्रवं तनु असरं यावत् शीतीकरणम् औषधं स्वादुदित्यन् च स्तम्भनं सर्वमेव तत् पित्तक्षाराग्निदग्धाये वम्यातिसारपीडिताः विषस्वेदार्थियोगार्थः स्तम्भनीयानि दर्शिताः वातमूत्रपुरीषाणां विसर्गे गात्रलाघवे हृदयोद्गारकण्ठस्य शुद्धौ तन्द्राक्लमे गते स्वेदजाते रुचौ च एव शुक्तिपासा सहोदये कृतं लङ्घनम् आदेश्यं निर्व्यते च अन्तरात्मनि पर्वभेदो अङ्गमर्दश्च कासाशोषो मुखस्य च शुक्प्रणाशो अरुचिस्तृष्णा दौर्बल्यं श्रोत्रनेत्रयोः मनसः सम्भ्रमो अभीक्षणम् ऊर्ध्ववातस्तमो हृदि देहाग्निबलनाशश्च लङ्घने कृते भवेत् बलं पुष्ट्युपलम्भश्च कार्यदोषविवर्जनं लक्षणं बृंहिते स्थौल्यम् अति च अत्यर्थबृंहिते कृताकृतलिङ्गं यत्लिङ्गे तद्धि स्तम्भिता स्याद्बले लब्धे यथोक्तश्च आमयैर्जितैः शावता स्तब्धगात्रत्वम् उद्वेगोऽनुसङ्ग्रहः हृद्वर्चो निग्रहश्च स्यात् अतिस्तम्भितलक्षणं लक्षणं च कृतानां स्यात् षण्णाम् येषां समासतः तदौषधानां धातूनाम् अशमो वृद्धिरेव च इति षट्सर्वरोगाणां प्रोक्ता सम्यगुपक्रमाः साध्यानां साधने सिद्धा मात्रा कालानुरोधिनाः भवति च दोषाणां बहुसंसर्गात् सङ्कीर्यन्ते हि उपक्रमाः षट्त्वं तु नातिवर्तन्ते त्रित्वं वातादयो यथा तत्र श्लोकाः इति अस्मिन् लङ्घनाध्याये व्याख्याता षडुपक्रमाः यथा प्रश्नं भगवता चिकित्सायैः प्रवर्तते इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने लङ्घनबृंहणयो नाम द्वाविंशोऽध्यायः त्रयोविंशोऽध्यायः अथातः सन्तर्पणीयम् अध्यायं व्याख्यास्यामः इति स्मः भगवान् आत्रेयः सन्तर्पयति यः स्निग्धैः मधुरैः गुरुपिच्छिलैः नवान्नैर्नवमध्यैश्च मांसैश्च अनुपवारिजैः गौरसैर्गौडिकश्चान्नैः पैष्टिकश्च अतिमातृशाः चेष्टाद्वेषे दिवा स्वप्नप्रशय्यान् सुखने रताः रोगास्तस्योपजायन्ते सन्तर्पणनिमित्तजाः प्रमेहपीडकाकोटकण्डुपाण्ड्वामयज्वराः कुष्ठान्यां प्रदोषाश्च मूत्रकृच्छ्रम् अरोचकाः तन्द्राक्लैब्यम् अतिस्थौल्यम् आलस्यं गुरुगात्रता इन्द्रियस्रोतसां लेपो बुद्धेर्मोहा प्रमीलकाः शोफाश्च एवं विविधाश्च अन्ये शीघ्रं प्रतिकुर्वताः शस्तम् उल्लेखनं तत्र विरेको रक्तमोक्षणं व्यायामश्च उपवासश्च धूमाश्च स्वेदनानि च सक्षोत्रश्चाभयाप्राशा प्रायो वृक्षान्नसेवनं चूर्णप्रदेहाये च उक्ताः कण्डुकोटविनाशनाः त्रिफला आरग्वदन्पाठा सप्तपर्णं सवत्सकं मुस्तं समदनं निम्बं जलेन उत्कट्यं पिबेत् तेन मेहादयो यान्ति नाशम् अभ्यस्यतो ध्रुवं मात्राकालप्रयुक्तेन सन्तर्पणसमुत्थिताः मुस्ताम् आरग्वदा पाठा त्रिफला देवदारु च श्वदंष्ट्रा खदिरो निम्बो हरिद्रे त्वक् च वत्सकात् रसम् येषां यथा दोषं प्रातः प्रातः पिबेत् नरः सन्तर्पणकृतैः सर्वैर्व्याधिभिः सम्प्रमुच्यते एभिश्च उद्वर्तन उद्धर्ष स्थानयोग उपयोजितैः त्वग्दोषा प्रशमं यान्ति तथा स्नेह उपसंहितैः कुष्ठं गोमेदको हिङ्गु क्रोञ्चास्ति त्र्यूषणं वचा वृषकैले स्वदंष्ट्रा च खरा वाचाश्मभेदकाः तक्रेण दधिमण्डेन बदर अम्लरसेन वा मूत्रकृच्छं प्रमेहिञ्च पीतमेद्यव्योपोहति तक्राभयप्रयोगैश्च त्रिफलायास्तथैव च अरिष्टानां प्रयोगैश्च यान्ति मेहादयाशमं त्र्यूषणं त्रिफलाक्षोदरं कृमिघ्नम् अजमोदकाः मन्त्वयं सत्त्वस्तैलं हितो लोहोत्काप्लुताः व्योषं विडङ्गं शीघ्रुणि त्रिफलां कटुरोहिणीं बृहत्यो हरिद्वे द्वे पाठाम् अतिविशां स्थिरां हिङ्गुकीबुकमूलानि यवानि धान्यचित्रकान् सोवर्जलम् अजाजिञ्च हपुषां चैति चूर्णयेत् चूर्णतैलघृतक्षोद्रभागास्युर्मानतासमाः
सक्तूनां षोडशगुणो भागा सन्तर्पणं पिबेत् प्रयोगाद् अस्य शाम्यन्ति रोगाः सन्तर्पणोत्थिताः प्रमेहा मूढवाताश्र कुष्ठान्य अर्षांसि कामलाः प्लीहा पाण्डवामयाशोः पुत्रकृच्छ्रम् अरोचकाः रुद्रोगो राजयक्ष्मा च कासाश्वासो गलग्रहाः क्रिमयो ग्रहणिदोषाः श्वैत्रं स्थौल्यम् अतीव च नराणां दीप्यते च अग्निः स्मृतिर्बुद्धिश्च वर्धते व्यायामनित्यो जीर्णाशि यवगोधूमभोजनाः सन्तर्पणकृतेर्दोषैः स्थौल्यं मुक्त्वा विमुच्यते उक्तं सन्तर्पणोत्थानाम् अपतर्पणम् औषधम् वक्ष्यन्ते स औषधश्च ऊर्ध्व अपतर्पणजागदाः देहाग्निबलवर्ण ओजाः शुक्रमांसपरीक्षयाः ज्वरकासानुबन्धश्च पार्श्वशूलम् अरोचकाः श्रोत्रदौर्बल्यम् उन्मादाः प्रलापोरुद्यथा विन्मूत्रसङ्ग्रहः शूलं जङ्घोरुत्रिकसंश्रयं पर्वास्ति सन्धिभेदश्च ये च नैवातजागदाः ऊर्ध्ववातादयः सर्वे जायन्ते ते अपतर्पणात् तेषां सन्तर्पणं तद्नेहि पुनराख्यातमौषधम् यत्तदात्वे समर्थन स्यादभ्यासे वा तदिष्यते सद्यक्षीणो हि सद्यो वै तर्पणम् एव अचीयते नरते सन्तर्पण अभ्यासात् चिरक्षीणस्तु पुष्यते देहाग्निदोषभैषज्यं मात्रा कालानुवर्तिना कार्यमत्वरमाणेन भैषजं चिरदुर्बले हेतामांसरसास्तस्मै पयांसि च घृतानि च स्नानानि बस्तयो अभ्यङ्गास्तर्पणास्तर्पणाश्रये ज्वरकासप्रसक्तानां कृशानां मूत्रकृच्छ्रिणां दृश्यताम् ऊर्ध्ववातानां वक्ष्यन्ते तर्पणाहिताः शर्करापिप्पलितैलघृतक्षुद्रैः समांशकैः सक्तुर्द्विगुणितो वृष्यस्तेषां मन्था प्रशस्यते सक्तवो मदिराक्षोदरं शर्करा च इति तर्पणं पिबेत् मारुतविन्मुत्र कफपित्तानुलोमनं फाणितं सक्तवो सर्पिर्दधिमण्डो अम्लकाञ्जिकं तर्पणं मूत्रकृच्छ्रम् उदावर्तहरं पिबेत् मन्था खर्जुरमृद्विका वृक्ष अम्ल अम्लिकदाडिमैः परुषकैः स अम्लिकैर्युक्तो मद्यविकारणम् स्वादुरम्लोज्जलकृताः सस्नेहो वृक्ष एव वा सद्यस्सन्तर्पणो मन्थाः स्थैर्यवर्णबलप्रदाः तत्र श्लोकः सन्तर्पणोत्तयरोगा ये च उपतर्पणात् सन्तर्पणीयते अध्याये सौषधाः परिकीर्तिताः इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने सन्तर्पणीयो नाम त्रयोविंशोऽध्यायः चतुर्विंशोऽध्यायः अथा तु विधिशोणित्यम् अध्यायं व्याख्यास्यामः इति अस्माः भगवानात्रेयः विधिना शोणितं जातं शुद्धं भवति देहिनां देशकालोकसात्म्यानां विधिर्यः सम्प्रकाशिताः तद्विशुद्धं हि रुधिरं बलवर्णसुखायुषा युनक्ति प्राणिनां प्राणाः शोणितं हि अनुवर्तते प्रदुष्टबहुतीक्ष्णोष्णैर्मद्दैरन्यैश्च तद्विधैः तथातिलवणक्षारैः अम्लैः कटुभिरेव च कुलत्थमाशनिष्पावत्तिलतैलनिषेवणैः पिण्डालुमूलकादीनां हरितानां च सर्वशः जलज अनुपबैलानां प्रसहानां च सेवनात् तद्य अम्लमस्तु सूक्तानां सुरासौवीरकस्य च विरुद्धानाम् उपक्लिन्नं पूतीनां भक्षणेन च भुक्त्वा दिवा प्रस्वपतां द्रवस्निग्धगुरुणि च अत्यादानं तथा क्रोधं भजतां च आतपानलौ छर्दिवेगप्रतिघातात् काले च अनवसेचनात् श्रम अभिघातसन्तापै अजीर्ण अध्यशनैस्तथा शरत्कालस्वभावाच्च शोणितं सम्प्रदुष्यति ततः शोणितजा रोगाः प्रजायन्ते पृथक्विधाः मुखपाको अक्षिरागश्च पूतिग्रहणास्य गन्धिता गुल्म उपकुश विसर्प रक्तपित्तप्रमीलकाः विद्रधिरक्तमेहश्च प्रदरो वातशोणितं वैवर्ण्यम् अग्निसादश्च पिपासा गुरुगात्रता सन्तापश्चति दौर्बल्यम् अरुचि शिरसश्चरुक् विदाहशन्नपानस्य तिक्तम्ल उद्कीर्णं क्लमाः क्रोधप्रचुरता बुद्धेः सम्मोहो लवणास्यता स्वेदाः शरीरदौर्गन्ध्यं मदकम्पस्वरक्षयाः तन्द्रानिद्रातियोगश्च तमसश्च अतिदर्शनं कण्डूरुकोटपिडका कुष्ठचर्मदलादयः विकाराः सर्व एवेते विज्ञेया शोणिताश्रयाः शीतोष्णस्निग्धरुक्षादैरुपक्रान्ताश्च ये गदाः सम्यक् साध्यान सिद्ध्यन्ति रक्तजांस्तान् विभावयेत् कुर्यात् शोणितरोगेषु रक्तपित्तहरिं क्रियां विरेकम् उपवासं च श्रावणं शोणितस्य च बलदोषप्रमाणाद्वा विशुद्ध्या रुधिरस्य वा रुधिरं स्नावयेज्जन्तोराशयं प्रसमीक्ष वा अरुणाभं भवेत् वातात् विशदं फेनिलं तनु पित्तात् पीतासितं रक्तं स्त्यायत्य औषधाच्चिरेण च ईषत्पाण्डुकफाद्दुष्टं पिच्छिलं तन्तुमद्घनं संसृष्टलिङ्गं संसर्गात् त्रिलिङ्गं सान्निपातकं तपनीयेन्द्रियगोपाभं पद्मालक्तसन्निभं
गुञ्जाफलसवर्णञ्च विशुद्धं विद्धि शोणितं नत्यूष्णशीतं लघुदीपनीयं रक्ते पणिते हितम् अन्नपानं तदा शरीरं हि अनवस्थितास्तु अग्निर्विशेषेण च रक्षितव्याः प्रसन्नवर्णेन्द्रियम् इन्द्रियार्थान् इच्छन्तम् अव्याहत्पक्तुर्वेगं सुखान्वितं तुष्टिबलोपपन्नं विशुद्धरक्तं पुरुषं वदन्ति यदा तु रक्तवाहिनी रससंज्ञावहानि च पृथक् पृथक् समस्ता वा स्रोतांसि कुपितामलाः मलिनाहारशीलस्य रजोमोहावृतात्मनाः प्रतिहत्यावतिष्ठन्ते जायन्ते व्याधयस्तदा मदमूर्च्छा सन्न्यासास्तेषां विद्याद्विचक्षणाः यथोत्तरं बलाधिक्यं हेतुलिङ्गोपशान्तिषु दुर्बलं चेतसा स्थानं यदा वायुः प्रपद्यते मनोविक्षोभयञ्चतोः संज्ञां सम्मोहयेत्तदा पित्तमेव कफश्चैवं मनोविक्षोभयत् संज्ञां नयत्याकुलतां विशेषाश्च अत्र वक्ष्यते सक्तानल्पद्रुता भाषं चलस्व किल चेष्टितं विद्यात् वातमदाविष्टं वृक्षशाव अरुणाकृतिं सक्रोधपरुषाभाषं सम्प्रहारकलिप्रियं विद्यात् पित्तमदाविष्टं रक्तपीतासिताकृतिं स्वल्पासम्बद्धवचनं तन्द्रालस्यमन्वितं विद्यात् कफमदाविष्टं पाण्डुं प्रध्यानतः सर्वाण्येतानि रूपाणि सन्निपातकृते मदे जायते शाम्यति क्षिप्रं मदो मध्यमदाकृतिः यश्चमद्यकृता प्रोक्तो विषजो रोधिरश्रियः सर्वैते मदानर्ते वातपित्तकपत्रयात् नीलं वा यदि वा कृष्णम् आकाशम् अथवा अरुणं पश्यंस्तमः प्रविशति शीघ्रं च प्रतिबुध्यते वेपथुश्च अङ्गमर्दश्च प्रपीडा हृदयस्य च कार्शं शावरुणाच्छाया मूर्छायै वातसम्भवे रक्तं हरितवर्णं वा वियत् पीतम् अथापि वा पश्यंस्तमः प्रविशति सस्वेदा प्रतिबुध्यते सपिपासा सन्तापो रक्तपीताकुलेक्षणः सम्भिन्नवर्चः पीतावो मूर्छायै पित्तसम्भवे मेघसङ्काशम् आकाशम् आवृतं वातमोघनैः पश्यंस्तमः प्रविशति चेराच्च प्रतिबुध्यते गुरुभिः प्रावृत्तैरङ्गैः यथैर्वार्द्रेण चर्मणा सप्रसेकासरुल्लासो मूर्छायै कफसम्भवे सर्वाकृतिसन्निपाताद् अपस्मार इवागतः स जन्तुं पातयत्याशु विना बिभत्सचेष्टितैः दोषेषु मदमूर्छाया कृतवेगेषु देहिनां स्वयम् एव उपशाम्यन्ति सन्न्यासो न औषधैर्विना वाग्देहमनसां चेष्टां माक्ष्यात्ति बलामलाः सन्न्यसस्तन्तबलं जन्तुं प्राणायतनसंश्रिताः स न सन्न्याससन्न्यस्ताः काष्ठीभूतो मृतोपमाः प्राणैर्वियुज्यते शीघ्रं मुक्त्वा सद्यफलाक्रियः दुर्गेऽम्बसि यथा मज्जद्भाजनं त्वरया बुधाः गृह्णीयात्तलं प्राप्तं तथा सन्न्यासपीडितम् अञ्जनान्यवपीडाश्च धूमाः प्रधमनानि च सूचिभिस्तोदनं शस्तं दाः पीडानकान्तरे लुञ्चनं केशलोम्नां च तन्तेर्दशनमेव च आत्मगुप्तावघर्षश्च हितं तस्यावबोधने सम्मूर्छितानि तीक्ष्णानि मद्यानि विविधानि च प्रभूतकटुयुक्तानि तस्यास्ये गालयेत् मुहुः मातुलुङ्गरसं तद्वत् महौषधसमायुतं तद्वत् सौवर्जलं दद्यात् युक्तं मद्याम्लकाञ्जुकैः हिङ्गूषणसमायुक्तं यावत् संज्ञाप्रबोधनं प्रबुद्धसंज्ञम् अन्नैश्च लघुभिस्तम् उपाचरेत् विस्मापनैः स्मरणाश्च प्रियश्रुतिभिरेव च पटुभिर्तवातादित्रशब्दैश्चित्रैश्च दर्शनैः स्रंसन उल्लेखनैर्धूमरञ्जनैः कवलग्रहैः शोणितस्याभिषेकश्च व्यायामो उद्घर्षणैस्तथा प्रबुद्धसंज्ञं मतिमान अनुबन्धम् उपक्रमेत् तस्य संरक्षितव्यं हि मना प्रलयहेतुतः स्नेहस्वेदोपपन्नानां यथा दोषं यथा बलं पञ्चकर्माणि कुर्वित् मूर्छायेषु मदेषु च अष्टाविंशत्य औषधस्य तथा तिक्तस्य सर्पिषाः प्रयोगाशस्य ते तद्वत् महता षट्फलस्य वा त्रिफलायाः प्रयोगो वा सघृतशौद्रशर्कराः शिलाजतुप्रयोगो वा प्रयोगोपयसोऽपि वा पिप्पलीनां प्रयोगो वा पयसा चित्रकस्य वा रसायनानां कौम्भस्य सर्पिषो वा प्रशस्यते रक्तावसेकात् शस्त्राणां सतां सत्त्ववताम् अपि सेवनात्मदमूर्छायाः प्रशाम्यन्ति शरीरिणां तत्र श्लोकौ विशुद्धं च विशुद्धं च शोणितं तस्य हेतवः रक्तप्रतोषजा रोगास्तेषु रोगेषु चौषधं मदमूर्छा यसन्न्यास हेतुलक्षणभेषजं विधिशोणितिके अध्याये सर्वम् एतत् प्रकाशितम् इति अग्निवेशकृते तन्त्रे चरकप्रतिसंस्कृते श्लोकस्थाने विधिशोणितयो नाम 24 अध्यायः।
समाप्तो योजना चतुष्कः। आतुरक्षास्तोत्रम्। कृत्याणां प्रतिघातार्थं तथा रक्षोभयस्य च रक्षाकर्म करिष्यामि ब्रह्मा तद् अनुमन्यतां। नागापिशाचगन्धर्वाः पितरो यक्षराक्षसाः अभिद्रवन्ति ये त्वान् ब्रह्माद्याघ्नन्तु तान् सदा। पृथिव्याम् अन्तरिक्षे च ये चरन्ति निशाचराः दिक्षु वास्तुनिवासाश्च पान्तु त्वां ते नमस्कृताः। पान्तु त्वन्मुनयो ब्राह्म्या दिव्या राजर्षयस्तथा पर्वताश्चैव नद्यश्च सर्वा सर्वे च सागराः। अग्निरक्षतु ते जिह्वान् प्राणान् वायुस्तथैव च सोमो व्यान् अपानन्ते पर्जन्याभिरक्षतु। प्रज्ञां ते वरुणो राजा समुद्रो नाभिमण्डनं चक्षुः सूर्यदिशश्रोत्रे चन्द्रमा पातु ते मनः। नक्षत्राणि सदा रूपं छायां पान्तु निशास्तव रेतस्त्वाप्यायन्त्यापो रोमाणि ओषधयस्तदा। आकाशं खानि ते पान्तु देहं तव वसुन्धरा वैश्वानरश्चिरः पातु विष्णुस्तव पराक्रमं पौरुषं पुरुषश्रेष्ठो ब्रह्मात्मानं ध्रुवो भ्रुवो। एता देहे विशेषेण तव नित्या हि देवताः एतस्त्वां सततं पान्तु दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि दीर्घमायुरवाप्नुहि। धन्यवाद।